इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। सुप्रसादः शोभनः प्रसादः अस्य अस्ति इति सुप्रसादः। अत्र धातुः षदृ विशरणगत्यवसादनेषु इति धातुः अर्थत्रये अयं धातुः उपदिष्टो वर्तते। अस्मादेव धातोः उपनिषत् इति शब्दः इत्येतद् भाष्ये प्रसिद्धम्। एवञ्च षदृ धातोः प्र इति उपसर्गः पूर्वं कर्तव्यः, पश्चात् घञ् प्रत्ययः कर्तव्यः, तदा प्रसादः इति शब्दो जायते। अनन्तरं शोभनः प्रसादः अस्य इति सुप्रसादः इति विग्रहो वक्तव्यः। यस्य भगवतः प्रसादः सर्वदा श्रेयस्करो भवति, कदापि भक्तानां हानिकरो न भवति इति कृत्वा भगवान् सुप्रसादः इत्युच्यते। यतोहि लोके दुष्टानां प्रसादः यदि भवति तेन अस्माकं तात्कालिकं फलं भवति तावदेव, पश्चात् क्लेश एव भविष्यति। परन्तु भगवतः प्रसादस्तु तथा नास्ति इति अत्र अभिप्रायः अवगन्तव्यः। सुप्रसादाय नमः इति चतुर्थ्यन्तम्। अनन्तरं प्रसन्नात्मा, अत्रापि पूर्वदेव धातुः स एव प्र उपसर्गपूर्वक षदृ धातोः कर्तृर्थे कतप्रत्ययः कर्तव्यः। तदानीं प्रसन्नः इति शब्दो लभ्यते। न प्रत्ययोऽपि भवति, रक्षन्तव्यं। न इति आदेशो भवति, न इति प्रत्ययो न इति आदेशो भवति, तदानीं प्रसन्नः इति भवति। आत्मशब्दस्तु पूर्वमेव उक्तः। प्रसन्नः आत्मा प्रसन्नात्मा, प्रसन्नश्चासौ आत्मा च प्रसन्नात्मा इति विग्रहः। अथवा प्रसन्नः आत्मा स्वरूपं यस्य सः प्रसन्नात्मा इति वा वक्तव्यं। प्रसन्नस्वरूपः यस्य स्वरूपं सर्वथा मङ्गलकरं वर्तते सः प्रसन्नस्वरूपः भगवान् तथाविधः इत्यभिप्रायेण प्रसन्नात्मा इति शब्दः निष्पद्यते। प्रसन्नात्मने नमः इति चतुर्थ्यां प्रयोक्तव्यम्। अनन्तरं विश्वधृक् इति विश्वशब्दः पूर्वमेव बहुवारम् उक्तः। विश्वं धृष्णोति इति विश्वधृक् इति विग्रहः। धृष्णोति इत्यस्य समर्थं करोति इत्यर्थः। तत्र निघृषा प्रागल्भ्ये इति कश्चन धातुः, ततः क्विप् प्रत्ययो भवति। एवञ्च विश्वं समर्थं करोति, विश्वं दृष्ट्वा तत् स्वकीय कार्य संपादनाय यथा समर्थं स्यात् तथा करोति प्रपञ्चम् इमम् इति अनेन अभिप्रायेण भगवान् विश्वधृक् इति स्तूयते। विश्वधृषे नमः इति चतुर्थ्यां प्रयोक्तव्यम्। तदनन्तरं विश्वभुक् इति विश्वं भुनक्ति पालयति इति विश्वभुक्। भुनक्ति इति भुजधातुः आत्मनेपदी परस्मैपदीभ्यां द्वेधा वर्तते। तत्र आत्मनेपदी प्रयोगे तस्य अनुभवति इत्यर्थः, परस्मैपदी प्रयोगे पालयति इत्यर्थः। एवञ्च विश्वं भुङ्क्ते इति विश्वभुक् इत्युच्यते चेत् विश्वम् अनुभवति, संसारम् अनुभवति, जीवभावेन अनुभवति परमात्मा इति वा विश्वभुक् इति वक्तुं शक्यते। नो चेत् पूर्वोक्तरीत्या विश्वं पालयति इत्यर्थेपि विश्वभुक् इति पदं प्रयोक्तुं शक्यते। भुजधातोः क्विबन्तरूपम् इदं भवति। विश्वभुजे नमः। अनन्तरं विभुः, विविधो भवति इति विभुः। सर्वाः देवताः भगवतः एव एकस्य परमेश्वरस्य महिमविशेषाः एकं सद्विप्रा बहुधा वदन्ति इत्यादि श्रुत्युक्तरीत्या इदं तत्र तत्त्वज्ञानिनां मध्ये प्रसिद्धं। तथा च तदनुसारेण विविधं भवति, विविधो भवति इति विभुः इति विग्रहो वक्तुं शक्यते। वि उपसर्गपूर्वकात् भू धातोः डु प्रत्ययः उकारान्त शब्दो भवति विभुः इति।
विभवे नमः। अनन्तरं सत्कर्ता सत्करोति इति सत्कर्ता सत्करोति इति लोके प्रसिद्धं सत्कारं करोति पूजयति इत्यर्थः सत्करोति कृ धातुः करोति डुकृञ्जकरणे इति धातोः करोति इति रूपं प्रसिद्धं तत्र कर्ता इति तु कृ धातोः तृजन्तरूपं तदिति शब्दः असु धातोः निष्पन्नः एवञ्च सन् कर्ता सत्कर्ता अथवा सच्छब्दस्य गतिसंज्ञाम् आदाय कुगतिप्रादयः इति समासो भवति तत् करोति इति सत्कर्ता इत्येव विग्रहो वाच्यः तत्कर्त्रे नमः। अनन्तरं तत्कृतः अन्यैः पूजितः इत्यर्थः अन्यैः भक्तैः सर्वैरपि अयं पूजितः भगवान् सत्कृतः भवति इति अर्थो लभ्यते। कृ धातोः कृतप्रत्ययान्तरूपं कृतः इति तत् कृतः सत्कृतः तत्कृताय नमः। अनन्तरं साधुः इति तत्र साधसंसिद्धौ इति कश्चन धातुः तस्य ण्यन्तं कृत्वा अनन्तरम् उन् प्रत्ययः साधुः इति रूपं लभ्यते। साधकत्वात् साधुः साधयति इति साधुः सर्वं साधयति इत्यभिप्रायेण साधुः इति शब्दो जायते। साधवे नमः इति चतुर्थ्यां भवति। अनन्तरं जह्नुः अन्यान् जहाति अयोग्यान् जनान् यः जहाति त्यजति सः जह्नुः ओहात्यागे इति त्यागार्थकः अयं धातुः ततः नु प्रत्ययः तेन जह्नुः इति पूर्वोक्ते अर्थे अयोग्यान् जनान् यः त्यजति सः भगवान् जह्नुः इत्युच्यते। ततः परं नारायणः इति प्रसिद्धं नाम नारायणशब्दस्य अनेकधा अर्थाः वर्ण्यन्ते तत्र प्रधानभूतम् अर्थं वयं मनसि स्थापयामः। तत्र नरशब्दः प्रथमं कर्तव्यः नृ धातोः अच् प्रत्ययं कृत्वा नरः इति शब्दः कर्तव्यः। नरो नाम आत्मा जीवात्मा इत्यर्थः। तेषां नराणाम् अयनं भवति अयम् इति कृत्वा नारायणः नराणाम् इति साक्षात् मास्तु नारम् इति शब्दः कर्तव्यः। नरशब्दं प्रथमतः कृत्वा तत्र जातम् इत्यर्थे अण् प्रत्ययं कृत्वा पुनः नारः इति शब्दः निर्मातव्यः तत्सम्बन्धी इत्यर्थः। तत्प्रयुक्तम् इदं जगत् ये नराः आत्मानः भवन्ति तेषां कर्मफलेन निर्मितम् इदं जगत् सर्वं नारम् इति शब्देन ग्रहीतुं शक्यते। तस्य सर्वस्य जगतः इत्युक्ते नाराणाम् अयनं पूर्वोक्तरीत्या आश्रयस्थानं प्रलयावस्थायां विशिष्य सूक्ष्मरूपेण स्थितस्य प्रपञ्चस्य आश्रयस्थानं भगवान् इति पुराणेषु वर्ण्यते। तदनुसारेण नारायणाम् अयनं नारायण अयनभूतः इत्यर्थे नारायणः इति शब्दो लभ्यते। अत्र नरसमूहः इत्यर्थेपि नारशब्दः अण् प्रत्ययेन निर्मातुं शक्यते। तर्हि ये नराः भवन्ति तेषां समूहः नारम् इति शब्देन उच्यते। नारस्य अयनः अयनभूतः नारायणः इत्यपि साक्षादेव व्युत्पत्तिः सम्भवति। पुंस्तु तु कथञ्चित् व्युत्पादनीयं लिङ्गे लिङ्गं तु प्रयोगाधीनम् इति रीत्या पुंस्त्वं कृत्वा नारायणः इति कर्तव्यम्। अथवा नरे जातानि नाराणि इति व्युत्पत्तिं कृत्वा जलानि उच्यन्ते। तत्र अयनं तानि अयनं तत्र अयनमिति न तानि अयनं भगवतो नारायणस्य भगवतो विष्णोः इत्येवं नारायणः इति शब्दः निरूपयितुं शक्यते। तत्रापि प्रलयसलिले पूर्वोक्तरीत्या प्रलयसलिले भगवान् एकाकी शेते इत्येवं पुराणेषु वर्णनं वर्तते। तदुपजीव्य नारायणः इति शब्दः निष्पादयितुं शक्यते। नारायणाय नमः इति प्रयोक्तव्यम्। तत्र नाम्नः माहात्म्ये व्युत्पत्त्यर्थस्तु कीदृशो भवतु इत्यत्र तत् नियामकं न भवति। व्युत्पत्त्या लभ्यस्य अर्थस्य माहात्म्यं यदि वर्धते तदानीमेव शब्दस्य महिमा वर्धते इति तु नास्ति। व्युत्पत्त्या कश्चन अर्थः स्तुत्युपयोगी अर्थो वक्तव्यः।
तावदेव अस्माकं तात्पर्यं। नाम्नस्तु माहात्म्यं कीदृशम् इति प्रकारान्तरेणैव निरूपणीयम् इति मध्ये उच्यते तावन्मात्रम्। अन्ते नरः इति नाम नयति इति नरः नुरुनये इति धातुः अच् प्रत्ययः नयति सर्वान् नियमयति अथवा अग्रे नयति श्रेयोमार्गं प्रति नयति श्रेयोमार्गं प्रदर्शयति इत्याद्यर्थः लभ्यते। तदनुसारेण तथाविधो भगवान् नरः इति शब्देन स्तूयते। नराय नमः इति चतुर्थ्यां प्रयोक्तव्यम्।